हरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशम् खड्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातर्नमामि गिरिशं गिरिजार्धदेहम् सर्गस्थितिप्रलयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोऽभिरामं संसाररोगहरमौषधमद्वितीयम् प्रातर्भयामि शिवमेकमनं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिभेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम् प्रातः समुद्धाय शिवं विचिन्त्य श्लोकत्रयं ये नुदिनं पठन्ति ते दुःखजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव शं भोः मनोनिवृत्तिः परमोपशान्तिः साति धवर्यामणिकर्णिका च ज्ञानप्रवाहविमलादिगङ्गा साकासिकाहं निजबोधरूपा येषामिदं कल्पितमिन्द्रजानं चराचरं भाति मनोविलासं सच्चित् सुखैका परमात्मरूपा साकासिकाहं निजबोधरूपा कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिव सर्वगतोन्तकर्ता सा काशिकाहं निजबोधरूपा कास्यामि काशीतकाशी काशी, काशी सर्वप्रकाशिका सा काशीविदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरं त्रिभुवनजननी व्यापिनी भक्तिश्रद्धा गयेयं निजगुरुचरणध्यानयोगः प्रयागः विश्वे सोऽयं तुरीयसकला जनमनः तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्थ मन्यत् किमस्ति वसति पुनस्तीर्ध मन्यत् किमस्ति प्रातः स्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशम् खण्डाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातर्नमामि गिरिशं गिरिजार्थदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगहरमौषधमद्वितीयम् प्रातन् भजामि शिवमेकमनं तमाद्यं वेदान्तवेद्यमनघं पुरुषौ महान्तं नामादिवेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम् प्रातः समुद्धाय शिवं विचिन्त्य श्लोकत्रयं ये नुदिनं पठन्ति ते दुःखजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव शं भोः परमोपशान्तिः सातीधवर्यामणिकर्णिका च ज्ञानप्रवाहविमलादिगङ्गा सा काशिकाहं निजबोधरूपा येष्यामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासम् सच्चित्सुखैका परमात्मरूप साकासिकाह निजबोधरूप कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेह

त्रिभुवनजननी व्यापिनी ज्ञानगङ्गा भक्तिश्रद्धा ध्यान निजगुरुचरणध्यानयोगः प्रयागः विश्वे सोऽयं तुरीयसकला जनमनः देहे सर्वं मदीये यदि वसति पुनस्तीर्ध मन्यत् किमस्ति वसति पुनस्तीर्ध मन्यत् किमस्ति प्रातः स्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशम् खण्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातर्नमामि गिरिशं गिरिजार्धदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगहरमौषधमद्वितीयम् प्रातन् भजामि शिवमेकमनं तमाद्यं वेदान्तवेद्यमनघं पुरुषौ महान्तम् नामादिभेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम् प्रातः समुद्धाय शिवं विचिन्त्य श्लोकत्रयं ये पठन्ति ते दुःखजातं ित्वा पदं यान्ति तदेव शं भोः मनोनिवृत्तिः परमोपशान्तिः सातिथवर्यामणिकर्णिका च ज्ञानप्रवाहविमलादिगङ्गा सा काशिकाहं निजबोधरूपा येष्यामिदं कल्पितमिन्द्रजानं चराचरं भाति मनोविलासं सच्चित्सुखैका परमात्मरूप साकाशिकाहं निजबोधरूप कोशेषु पञ्चस्वधिराजमाना ీర్భవానీ ప్రతిహ గేహం సాక్షీ శివ సర్వతోంతకర్త సాశీకాహం నిజబోధ క్యా కాశీత కాశీ కాశీ సర్వ్రకాశి సా కాశీ విదిత तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरं त्रिभुवनजननी व्यापिनी ज्ञानगङ्गा भक्तिश्रद्धा निजगुरुचरणध्यानयोगप्रयागः निजगुरुचरणध्यानयोगः तुरीयसकला जनमनःसाक्षीभूतोन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्ध मन्यत् किमस्ति वसति पुनस्तीर्ध मन्यत् किमस्ति प्रातः स्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशं खण्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातन्नमामि गिरिशं गिरिजाधदेहम् सर्गस्थितिप्रलयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोऽभिरामं संसाररोगहरमौषधमद्वितीयं प्रातन् भजामि शिवमेकमनं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिभेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम् प्रातः समुद्धाय शिवं विचिन्त्य श्लोकत्रयं ये पठन्ति ते दुःखजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव शिं भोः मनोनिवृत्तिः परमोपशान्तिः च ज्ञानप्रवाहविमलादिगङ्गा साकासिकाहं निजबोधरूपा यस्यामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित्सुखैका परमात्मरूप साकासिकाहं निजबोधरूपा ು ಪಂಚಸ್ವಧಿ ಬುಧಿರ್ಭವ ಪ್ರತಿಹೇಹ ಸಾಕ್ಷಿ ಶಿವಂತಕರ್ತ ಸಾ ಕಾಶಿ ಕಾಂ ನಿಜಬೋಧ ಕಾಶಿ ಕಾಶೀತ ಕಾಶೀ ಕಾಶೀ सा काशीविदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरं त्रिभुवनजननी व्यापिनी भक्तिश्रद्धा भक्तिश्रद्धागयेयौ निजगुरुचरणध्यानयोगप्रयागः विश्वे सोऽयं तुरीयसकला तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्ध मन्यत् किमस्ति वसति पुनस्तीर्ध मन्यत् किमस्ति प्रातस्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशम् खण्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातर्नमामि गिरिशं गिरिजार्थदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामम् संसाररोगहरमौषधमद्वितीयम् तन् भजामि शिवमेकमनं तमाद्यं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिवेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम् प्रातः समुद्धाय शिवं विचिञ्च श्लोकत्रयं ये पठन्ति ते दुःखजातं बहुजन्मसंचितं सञ्चितं हित्वा पदं यान्ति तदेव शं <laughs> परमोपशान्तिः सातीधवर्यामणिकर्णिका च ज्ञानप्रवाहविमलादिगङ्गा सा काशिकाहं निजबोधरूपा येषामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित् सुखैका परमात्मरूप साकासिकाहं निजबोधरूप कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिव सर्वगतोन्तकर्ता साकाशिकाहं निजबोधरूपा काश्यामि काशी काशी सर्वप्रकाशिका सा काशीविदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरम् त्रिभुवनजननी व्यापिनी ज्ञानगङ्गा भक्तिश्रद्धा गयेयं निजगुरुचरणध्यानयोगः प्रयागः विश्वे सोऽयं तुरीयसकला जनमनःसाक्षीभूतोन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्ध मन्यत् किमस्ति वसति पुनस्तीर्ध मन्यत् किमस्ति इति श्रीशिवप्रातस्मरणपञ्चकस्तोत्रं सम्पूर्णम्